नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुवाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रयुगकोटिधारिणे नमः। अद्यतनस्य कार्यक्रमस्य प्रवर्तकत्वेन केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरस्य प्राध्यापकाः प्रकाशरञ्जन महोदयाः यद्यपि इदानीं ते युवानः सन्ति, परञ्च शास्त्रे कृतभूरि परिश्रमाः यशस्विनः सन्ति। अतः एतादृशाय कार्यक्रमाय ते मया साधुवादेन सभाज्यन्ते। अयं हि उपक्रमः वेदविभागेन समायोजितः। कथं न स्यात्, यतोहि वेदः एव सर्वेषामपि ज्ञानानां मूलं, किञ्च सर्वेषामपि धर्माणामपि मूलं वेदाः एव सन्ति। अतएव भगवता मनुना उक्तं सर्वज्ञानमयो हि सः, अर्थात लोके यावन्ति ज्ञानानि वर्तन्ते, यावन्तश्च धर्माः वर्तन्ते, तेषां समेषां ज्ञानानां धर्माणां च निधिः वेद एव अस्ति। वेदस्य विषये चर्चा अस्ति। वेदाः पौरुषेयाः अपौरुषेयाः वा इति। तत्र जे वयम् आस्तिकाः प्रायः वैयाकरणाः वेदान्तिनः मीमांसकाः ते वेदाः अपौरुषेयाः इति मन्वते। ये नैयायिकाः सन्ति, तेषामपि वेदानां विषये महती श्रद्धा दृश्यते। यदि पौरुषेयाः अपि कैश्चिद् अङ्गीक्रियन्ते चेत् तत्रापि पुरुषः कश्चित् दिव्यात्मा रूपः उत्तमः अव्ययः इति ग्राह्यो भवति। अतएव गीतायां भगवता श्रीकृष्णेनापि उक्तम् उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः। यह परमात्मा, यह ईश्वरः तेन कदाचित् प्रदत्तः, तेन कदाचित् लब्धः एष वेदः। यदि अपौरुषेयाः इति श्रूयन्ते तदा तेभ्यः ईश्वरेभ्यः अपि प्राक् वेदाः आसन्। इदानीमपि नैरन्तर्येण ते वेदाः सन्ति। ये अस्माकं ऋषयः बभूवुः साक्षात्कृतधर्माणः, तैः नित्याः वेदरूपाः मन्त्राः दृष्टाः। एवं च ते मन्त्राः शिष्यपरम्परया तेभ्यः अस्मान् यावत् प्राप्ताः सन्ति। अतः वेदाः
अपौरुषेयाः इति अस्माभिः स्वीक्रियन्ते। अत्र वेदविषये चर्चा अस्ति यद् ब्रह्मणः निःश्वसितो भूताः वेदाः इति। यथा अस्माकं श्वासाः प्रश्वासाः उद्गिरन्ति तथैव ब्रह्मणः हृदयात् एते निःश्रिताः सन्ति। अतः सृष्टेरारम्भात् किञ्च सृष्टेः प्रागपि वेदाः आसन्, इदानीमपि वेदाः वर्तन्ते इति। स च वेदः प्राक् एक एव आसीत्, कालान्तरे स एकः प्रणवरूपः त्रिधा व्यभज्यत। तथा हि श्रुतिः एकः प्रणवस्त्रिधा व्यभज्यत इति ऋग्यजुस्साम भेः। पुराणेष्वपि कथा प्रवर्तते यद् ब्रह्मणा व्यासः प्रोक्तः वेदान् व्यस्तुमिति। यतो हि मनुष्याः अल्पायुषः, तेषु मेधा या ह्रासः क्रमशः जातः। अतः सर्वेषां भूतानाम् उपकारार्थं वेदव्यासेन एते वेदाः व्यस्ताः। ऋग्यजुस्सामभिः त्रिधा विभक्तः इति। अतः वेदस्य अपरं नाम त्रयी इति। श्रुतिः त्रयी, आम्नायः, अनुश्रवः। श्रवणात् श्रुतिः वर्तते। वेदस्य परंपरा श्रवणात् एव भवति। यज्ञोपवीत संस्कारादनन्तरं गुरोः सकाशम् उपविश्य गुरोः मुखात् उच्चरितान् मन्त्रान् छात्राः शिष्याः वा गृह्णन्ति शृण्वन्ति। अतः एते वेदाः श्रुतिपदवाच्याः भवति। पश्चात् श्रूयते इति अनुश्रवः। गुरोः उच्चारणाद् अनन्तरम् एते मन्त्राः श्रूयन्ते शिष्यैः। अतः अनुश्रवः इत्यपि उच्यते। अतः तत्र पुरुषसूक्तेषु अपि अस्माभिः दृष्टं यत् ऋक् यजुः साम इति त्रयाणामपि तत्र उल्लेखः कृतः अस्ति। तस्मात् यज्ञात् ऋचः सामान् यज्ञिरे छन्दागुंसि जज्ञिरे इति। परञ्च चत्वारो वेदाः इति प्रसिद्धिः वर्तते। तत्र श्रूयते यत् अथर्वाङ्गिरोभ्यां ऋषिभ्यां केचन मन्त्राः दृष्टाः। ते च तैर्दृष्टाः मन्त्राः अथर्ववेद इति नाम्ना ख्याताः सन्ति। अतः चत्वारो वेदाः इति प्रसिद्धिः वर्तते। यद्यपि ज्ञानानां विद्यानां तत्र स्थानानि 14 प्रोक्तानि सन्ति पुराणेषु। एवं च उपवेदानां यदि ग्रहणं क्रियेत तदा 18 विद्यास्थानानि उच्यन्ते। तथा हि तत्र इति 14 विद्याः एवं च उपवेदान् संगृह्य 18 विद्याः सन्ति। इदानीं मम कृते विषयः प्रदत्तः अस्ति वेदांगेषु व्याकरणमिति। यथा हि कस्यचित् शरीरस्य कृते तस्य अङ्गानां महत्त्वं भवति, तथैव वेदरूपस्य शरीरस्य कृते अङ्गानां महत्त्वं भवति। यदि अङ्गे क्लेशः स्यात् तदा
शरीरेपि क्लेशः अनुभूयते तथैव यावत् समेषां षण्णामपि अङ्गानां सम्यक्तया ज्ञानं न स्यात् तावत् पर्यन्तं वेदानाम् अभिप्रायान् ज्ञातुं न वयं सक्षमाः स्याम्। अतएव भगवता पतञ्जलिना स्वकीये महाभाष्ये उक्तं ब्रह्मणेन निष्कारणो षडङ्गो वेदो ध्येयो ज्ञेयश्च इति। तत्र निष्कारणो इत्यस्य अर्थः अस्ति यत् दृष्टकारणाभावेपि यद्यपि किमपि दृष्टं प्रयोजनं नास्ति अथापि ब्राह्मणेन वेदाः नूनम् अध्येतव्याः वेदाङ्गानि च नूनं तैः अध्येतव्यानि इति। यथा च ब्राह्मणानां कृते सन्ध्यावन्दनम् अहरः सन्ध्यामुपासीत इति नित्यकर्मत्वेन विहितो वर्तते तथैव ब्राह्मणानां कृते वेदानाम् अङ्गानां च अध्ययनं नित्यत्वेन कर्तव्यतया शास्त्रेषु उच्यते इति। सर्वेषाम् अपि यद्यपि अङ्गानां महत्त्वं वर्तते षडङ्गानि वर्तन्ते भवन्तः विज्ञाः एव सन्ति। छन्दः पादौ तु वेदस्य हस्तः कल्पोत पठ्यते ज्योतिषामयनं चक्षुर्निरुक्तं श्रोत्रमुच्यते शिक्षा घ्राणं तु वेदस्य मुखं व्याकरणं स्मृतं तस्मात् साङ्गमधीत्यैव ब्रह्मलोके महीयते इति पाणिनीयशिक्षायाम् उच्यते। तेषु यद्यपि सर्वेषामपि अङ्गानां स्वकीयमहत्त्वं वर्तते एव यथा शिक्षा तत्र मात्रा बलादीनां ज्ञानं भवति तत्र मात्रा बलं यदि सम्यक्तया अस्माभिर्न ज्ञातं स्यात् तदा तस्य मन्त्रस्य अर्थे भेदः स्यात् अर्थे वैगुण्यं स्यात्। अतः तत्र शिक्षाया अपि ज्ञानम् आवश्यकम्। एवं च ज्योतिषशास्त्रस्य महत्त्वम् अध्ययनार्थं यदि उपयुक्तः समयः स्यात् तदा विशेषमहत्त्वाधायकं भवति। यज्ञादिषु अपि समयस्य महत्त्वं दरीदृश्यते अतएव उपयुक्ते काले अध्ययनं प्रारम्भः स्यात् उपयुक्ते काले यज्ञादिकम् अनुष्ठानं भवेत्। एतदर्थं ज्योतिषशास्त्रस्य महत्त्वं वर्तते। तथैव व्याकरणशास्त्रस्य महत्त्वं वर्तते। तत्र अर्थबोधनाय व्याकरणस्य महत्त्वं पदपदार्थबोधनाय न हि पदपदार्थज्ञानेन वाक्यार्थज्ञानं सम्भवति यतोहि तत्र नियमः वर्तते यद् वाक्यार्थज्ञाने पदार्थज्ञानं कारणं पदार्थज्ञाने च तत्र प्रकृतिप्रत्ययार्थस्यापि ज्ञानम् आवश्यकं भवति। अतः पदार्थज्ञानं हि व्याकरणाधीनं वर्तते। अतएव तत्र महाभाष्ये भगवता पतञ्जलिना स्वयमेव उक्तं प्रधानं च षट्स्वङ्गेषु व्याकरणमिति। यथा शरीरे सर्वेषामपि अङ्गानां स्वकीयं महत्त्वं भवत्येव तथापि मुखस्य किमपि विशिष्टं महत्त्वं भवति। अतएव विवाहसमये वरस्य कन्यायाश्च प्रथमतया मुखस्य दर्शनं भवति। वरः कीदृशः कन्या वा कीदृशी इति न क्वापि लोके दृश्यते यत् पादस्य पृष्ठस्य हस्तस्य कर्णस्य वा दर्शनं भवति प्रथमतया मुखस्य दर्शनं भवति। अतः यथा शरीरेषु मुखस्य प्राधान्यं वर्तते तथैव मुखमिव प्रधानत्वात् व्याकरणस्य मुख्यत्वं वर्तते इति। सर्वेपि वैयाकरणाः स्युः नैयायिकाः स्युः साहित्यिकाः वा स्युः ये केचन सन्ति
ते सर्वे एकमत्येन एवं स्वीकुर्वन्ति यद् व्याकरणं हि सर्वशास्त्रमूलं वर्तते। अतः व्याकरणशास्त्रस्य वेदांगेषु प्राधान्यं वर्तते इति सर्वसिद्धं वर्तते। इदानीं जिज्ञासा क्रियते यद् व्याकरणस्य प्रयोजनं कथमिति। यतो हि स्वयं भाष्यकारः ब्रूते यद् द्विविधाः शब्दाः वर्तन्ते, लौकिकाः शब्दाः, वैदिकाः शब्दाश्च। लौकिकानां शब्दानां ज्ञानं लोकव्यवहारेण भवति। यदा कश्चित् तत्र उत्तमवृद्धः मध्यमवृद्धम् उद्देश्य गाम् आनय इति वाक्यम् उच्चारयति, तदा तत्र पार्श्वस्थो बालः श्रुत्वा व्यवहारेण विजानाति यद् अस्य वाक्यस्य अयमर्थः इति। लौकिकाः ये शब्दाः सन्ति तेषामपि ज्ञानं लोकव्यवहारेण, ये च वैदिकाः शब्दाः सन्ति तेषामपि ज्ञानं वैदिकव्यवहारेण यज्ञादिना स्यात्, तदा व्याकरणस्य तु निष्प्रयोजनमेव। उक्तञ्च तत्रैव भाष्ये वेदान्नो वैदिकाः शब्दाः सिद्धा लोकाच्च लौकिका अनर्थकं व्याकरणमिति। एतादृश विप्रतिपन्न बुद्धिर्यः भवति तेभ्यः भगवता पतञ्जलिना व्याकरणस्य तत्र प्रयोजनानि उक्तानि। अतः तत्रैव जिज्ञासितं यत् किं पुनरस्य प्रयोजनानि इति। तत्र समाहितं रक्षोहागमलघ्वसन्देहा प्रयोजनमिति। यद्यपि तत्र अन्यान्यपि प्रयोजनानि वर्तन्ते, परञ्च तेषु पंच मुख्य प्रयोजनानि भाष्यकारेण तत्र उपदिष्टानि। रक्षा, ऊह, लघु, आगमः, असन्देहश्च। तत्र प्रथमतया अस्ति रक्षार्थं वेदानाम् अध्येयं व्याकरणम्। एतेन सिद्ध्यति यद् व्याकरणेन वेदरक्षणं संभवति। कथं व्याकरणेन वेदरक्षणं संभवति तत्रैव भगवता पतञ्जलिना उक्तं यत् लोके ये प्रकृतिप्रत्ययाः, येषां प्रकृतिप्रत्ययानां लोपः न दृश्यते, वेदे कदाचित् तत्र वर्णानां लोपः दृश्यते। अतः सन्देहः भवति यत् लोके प्रसिद्धः कश्चित् अन्यः शब्दः आसीत्, वेदे तादृशः शब्दः नायम्, अतः अयं शब्दः अशुद्धः स्यात्। परञ्च यो हि वैयाकरणः भवति स जानाति लोपागम वर्ण विकारज्ञो हि सम्यक् वेदान् परिपालयिष्यति इति। यः लोपम आगमम वर्ण विकारम सम्यक्तया विजानाति स जानाति यत् लोके यस्य वर्णस्य लोपो न भवति, वेदे च कदाचित् तस्य वर्णस्य लोपः जायते। अतः लोकवेदयोः शब्दे क्वचित् पार्थक्यं वर्तते। उदाहरणार्थं भवन्तः पश्यन्तु, तत्र हिरण्मयेन इति व्यवहारः जायते। लोके हिरण्यम् इत्येकं शब्दं, मयट् इति प्रत्ययः, परञ्च वेदे यकारस्य लोपः जायते हिरण्मयम् इति। हिरण्मयेन पात्रेण तत् सत्यस्यापि हितं मुखमिति। परञ्च ये वैयाकरणः न सन्ति ते हिरण्मयम् इति पदम् अशुद्धं ज्ञास्यन्ति इति। किञ्च अन्यदपि उदाहरणं वर्तते। लोके आत्मन् शब्दस्य तृतीयायां भवति आत्मना, परञ्च वेदे त्मना इति प्रयुज्यते। तत्र आङ्गः आकारस्य लोपः जायते। त्मना इति वैदिकः शब्दः, आत्मना इति लौकिकः शब्दः। येन व्याकरणं नाधीतं स्यात् ते तु त्मना इति वैदिकं
शुद्धम अपि शब्दम अशुद्धम ज्ञास्यन्ति। एवमेव लोके अदूहत इति रूपं प्रसिद्धम् अस्ति। दुह धातो लुङि आत्मने पदे प्रथम पुरुषस्य बहुवचने अदूहत इति रूपं जायते। परञ्च वेदे लोपस्तात्मने पदेषु इति सूत्रेण तकारस्य लोपः जायते। एवं च तत्र रुडागमो जायते। तेन अद्रुर् इति रूपं जायते। यदि च व्याकरणस्य ज्ञानं न स्यात् तदा लोके अदूहत इति रूपं दृष्ट्वा वेदे च अद्रुर् इति रूपं दृष्ट्वा तत् भ्रमः स्यात्। अतः यः व्याकरणं जानाति स साध्वसाधु विज्ञानवान् भवति। अतः जानाति असौ शब्दः वेदे साधु अदौ असौ शब्दश्च लोके साधु इति। एवं च अन्यान्यपि अनेकानि उदाहरणानि वर्तन्ते, यथा उद्ग्राभं निग्राभं च। तत्र उत् पूर्वकस्य तत्र ग्रह धातोर्घय लोके दृश्यते। उदिग्रहाः इति सूत्रात् घय। परञ्च वेदे नि उपसर्ग पूर्वकादपि तत्र ग्रह धातोर्घय। एवं च तत्र हस्य भकारः आदेशः भवति। ऋग्रहोर्भश्छन्दसि ऋग्रहोर्भश्छन्दसि हस्य चेति वक्तव्यम् इति वार्तिकम्। तदा उद्ग्राभः निग्राभः अत्र हकारस्य भकारः जातः। लोके घय प्रत्ययस्तु सिद्धं, परञ्च वेदेपि घय प्रत्ययः भवति। यदि वैदिकं व्याकरणं ज्ञातं न स्यात् तदा तेन ज्ञातं न स्यात्। अतः व्याकरणस्य ज्ञानं वेदरक्षार्थम् आवश्यकं वर्तते। किञ्च तत्रैव अन्यदपि तत्र प्रयोजनं दत्तम् ऊहाः। तत्र वेदे मन्त्राः न सर्वाभिर्विभक्तिर्वेदे मन्त्राः निगदिता न च सर्वेषु लिङ्गेषु ते चावश्यं यज्ञगतेन पुरुषेण यथा यथं विपरिणमयितव्याः तान्न वैयाकरणः शक्नोति यथा यथं विपरिणमयितुम्। अर्थात ये वेदे ये मंत्राः सन्ति ते मंत्राः सर्वेषु लिंगेषु उक्ताः न भवन्ति, न च सर्वाभिः विभक्तिभिः उक्ताः भवन्ति। अतः ये याज्ञिकाः पुरुषाः भवन्ति ते प्रयोगदृष्ट्या परिवर्तनं कुर्वन्ति। एतत् हि सम्यक् परिवर्तनं वैयाकरणैरेव कर्तुं शक्यते। अतः यदि व्याकरणस्य ज्ञानं न स्यात् तदा तत्र विभक्ति परिवर्तनम् एवं च वचन परिवर्तनं कर्तुं न शक्यते इति। अतएव मीमांसा ग्रंथेषु अपि वक्तं प्रकृतिवत् विकृति कर्तव्या इति। तत्र यः यागो भवति तत्र कश्चित् मंत्रः अस्ति, अग्नये त्वा जुष्टं निर्वपामि। अत्र प्रकृतिर्वर्तते त अग्नये इति अग्नि उद्देश्य तत्र द्रव्यादि से यज्ञ निक्षेपः क्रियते। तो अग्नि इत्यस्य अग्नये इति। परञ्च ततो अग्रे वर्तते सौर्जं निर्वपेत ब्रह्मवर्चस्कामः। अत्र सौर्जं निर्वपेत ब्रह्मवर्चस्कामः अत्र प्रकृतेरुल्लेखः नास्ति। तदा सूर्याय इति यत् परिवर्तनं क्रियते तत्र प्रकृतेः परिवर्तनम् अस्ति, प्रातिपदिकस्य परिवर्तनं क्रियते। तत्तु व्याकरणज्ञानमन्तरेण न सम्भवति। एवं क्वचित् लिङ्गस्यापि परिवर्तनं भवति। यथा आपः इति शब्दः प्रयुज्यन्ते। आप शब्दः नित्यबहुवचनान्त स्त्रिङ्गशब्दः। परञ्च यदि पुनः तत्र आज तत्र नपुंसकलिङ्गस्य प्रयोगः स्यात्। एतादृशं यत् परिवर्तनम् रूपं तत्तु व्याकरणज्ञानमन्तरेण न सम्भवति। अतः तत्र
वे वेदांगेषु व्याकरणस्य प्राधान्यम् उक्तं वर्तते। किंच वयं जानीम एव यत् मनुष्याणां कृते तत्र पुरुषार्थचतुष्टयं वर्तते, धर्मार्थ काम मोक्षाख्याः। तत्र पुरुषेभ्यः चतुष्टयम्, अतः पुरुषार्थचतुष्टयम्। एतेषु चतुर्षु पुरुषार्थेषु ये आदितस्त्रयः पुरुषार्थाः ते अनित्याः वर्तन्ते। नैः कश्चित् जनः सदा धर्मवान् एव दृश्यते, कदाचित् तस्य धर्मस्य क्षयो जायते। अतएव उच्यते क्षीणे पुण्ये मर्त्यलोकमाविशन्ति। तो यदि पुण्यस्य धर्मस्य क्षयः न स्यात् तदा स कथं पुनः स्वर्गं सम्प्राप्य मर्त्यं प्राप्नोति। एतेन ज्ञायते धर्मस्यापि क्षयः भवति, एवं च अर्थस्यापि क्षयः भवत्येव, कामस्यापि क्षयः भवत्येव। यथा यथा अवस्था वर्तते तथा तथा क्षयः जायते इति शक्तेः क्षयः भवत्येव। परञ्च मोक्षाख्यः यः पुरुषार्थः वर्तते स नित्यः भवति। अतः अस्माभिः नित्यस्य पुरुषार्थस्य कृते प्रयत्यते इति। तत्र मोक्षाख्यो यो हि नित्यः पुरुषार्थः किं रूपः इति विषये इदानीं न वक्ष्यामि। यतो हि शास्त्रान्तरेषु मोक्षस्य स्वरूपं पृथक् पृथक् उपदिष्टं वर्तते। कश्चित् आत्मज्ञानमेव मोक्षः, कश्चित् जीवपरमात्मनोरैक्यं मोक्षः, इत्यादि दुःखत्रयाभिघात एव मोक्षः इति शास्त्रान्तरदृष्ट्या मोक्षस्य अपि तत्र स्वरूपं पृथक् पृथक् वर्तते। परञ्च तस्य मोक्षस्य प्राप्तये यदि कश्चन सरलः उपायः ऋजुवा पन्थाः अस्ति तदा स अस्ति व्याकरणम्। मया न उच्यते, भर्तृहरिणा स्वकीये वाक्यपदीये ग्रन्थेऽप्युक्तम् इदमाद्यं पदस्थानं सिद्धिसोपानपर्वणाम् इयं सा मोक्षमाणानाम् अजिह्वाराजपद्धतिः। अर्थात ये केचन जनाः मोक्षम् ईहन्ते तेषां कृते इदं व्याकरणं तत्र प्रथमं सोपानं वर्तते। प्रथमं पर्व वर्तते। पर्व नाम सोपानं। यथा प्रासादे आरोढुं तत्र अनेकानि तत्र पर्वाणि वर्तन्ते। तत्र प्रथमं पदस्थानं यत् भवति मोक्ष प्राप्तये च व्याकरणं तथैव प्रथमं पर्व वर्तते, प्रथमं सोपानं वर्तते। किंच मोक्ष प्राप्तये अथवा गंतव्य स्थान प्राप्तये यथा अनेके पंथानाः भवन्ति, केचन पंथानाः उत्पथाः भवन्ति, केचन पंथानाः सरलाः भवन्ति, केचन पंथानाः प्रसिद्धाः भवन्ति, श्रेष्ठाः भवन्ति। तत्र व्याकरणस्य किं स्थानं? राजपद्धतिः। अर्थात पद्धतीनां राजा वर्तते। पद्धतिषु प्रधानः वर्तते। अजिह्वा वक्रं नास्ति, ऋजु वर्तते। अतः व्याकरण अध्ययनेन मोक्षाख्यः यः नित्यः पुरुषार्थः सोऽपि सरलतया प्राप्तुं शक्यते इति। कथमिति? व्याकरणेन साध्वसाधु ज्ञानम्, अयं शब्दः साधुः, अयं शब्दः असाधुः इत्यस्य विवेकः व्याकरणेन ज्ञायते।
यतो हि व्याकरणेन प्रकृति प्रत्ययानां ज्ञानं भवति। एषा प्रकृतिः अयञ्च प्रत्ययः एतयोर्संगमनेन अयं शब्दः निष्पन्नः। अस्याः प्रकृतेः अयं अर्थः, अस्य प्रत्ययस्य अयं अर्थः, अतः अस्य पदस्य अयम् अर्थः, अस्य पदस्य अयम् अर्थः, अस्य च अयम् अर्थः, अतः अस्य वाक्यस्य अयम् अर्थः इति व्याकरणज्ञानेनैव भवति। एवं न वक्तुं शक्यते यत् सर्वे शब्दाः असाधवः एव सन्ति उताहो सर्वे शब्दाः साधवः एव सन्ति। तत्र अर्थविशेषे कश्चन साधु, अर्थविशेषे कश्चन असाधु भवति। यथा च घोट के अर्थे अश्व शब्दः साधुः, परंच अश्व शब्दः असाधु, परंच निर्धने अर्थे अश्व शब्दः साधु, अश्व शब्दः असाधु। अतः कः शब्दः कस्मिन् अर्थे साधु, कः शब्दः कस्मिन् अर्थे असाधु, एतस्य ज्ञानं व्याकरण शास्त्रेणैव सम्भवति। अतः साधु असाधु शब्द ज्ञानेन साधुभिः प्रयोक्तव्यं न साधुभिः, साधु शब्दानेव प्रयोक्तव्यं न साधु शब्दान् इति स्मृति वाक्यं स्मृत्वा साधु शब्द प्रयोगेन पुण्यं भवति। अर्थ ज्ञानं तु असाधु शब्देनापि संभवति। अतएव भगवता पतंजलिना स्वकीये महाभाष्ये उक्तं समानायाम अर्थावगतिः शब्दैश्च अशब्द अपशब्दैश्च, अर्थात अर्थावगतिस्तु शब्देनापि भवति अपशब्देनापि भवति, परंच शब्देन यदि ज्ञानं भवति तत् पुण्यजनकं भवति। अतः साधु शब्दः यः भवति तस्मिन् पुण्यजनकतावच्छेदकत्वं स्वीक्रियते। अतः ये आस्तिकाः भवन्ति ते साधु शब्दान् एव प्रयुनक्ति। अतः साधु शब्द ज्ञानाय अपि व्याकरणस्य अध्ययनम् आवश्यकम्। किंच सर्वेषामपि साधु शब्दानां ज्ञानं साकल्येन न संभवति केनापि। यतोहि संस्कृत वाङ्मयस्य एतद् महत्त्वं वर्तते यत् शब्दानामपि अनन्त्यं वर्तते। अतः सर्वेपि शब्दाः अस्माभिर्ज्ञातुं न शक्यन्ते व्याकरण ज्ञानमन्तरेण। तथा ही श्रूयते स्वयं भगवान पतंजलि महाभाष्ये उक्तं यत् एकदा देवराजो इन्द्रः देवगुरुं बृहस्पतिं प्रोवाच सर्वान् शब्दान् श्रावयेद् भवान् इति। तदा बृहस्पति इंद्राय दिव्यं वर्षसहस्रं प्रतिपदक्तानां शब्दानां पारायणं प्रोवाच। नान्तं जगाम किं पुनरद्यत्वे यः खलु चिरञ्जीवति वर्षशतं जीवति। त इंद्रस्तत्र अध्येता बृहस्पतिश्च तत्र प्रवक्ता। अत्ताभ्यां प्रतिपदानां उच्चारणं यदि असंभवं जातं तदा अस्मादृशेन कथं स्यात्। अतः तत्र उत्सर्गापवादन्यायेन लघुना उपायेन व्याकरण ज्ञानेन सर्वेषां शब्दानां ज्ञानं सुलभतया भवति। अतएव तत्र उक्तं लघ्वर्थं चाध्येयं व्याकरणम्। अर्थात लघुना उपायेन सर्वेषां शब्दानां ज्ञानं भवेत् एतदर्थं व्याकरणम् आवश्यकं भवति। तत्र दृष्टान्तमपि तेन दत्तं यत् एकं च सामान्यं वर्तते कर्मण्यन् इति सूत्रम्। अर्थात कर्मकारकी उपपदे तत्र कर्तर्थे धातु अण् प्रत्ययो भवति। कुम्भं करोति इति कुम्भकारः। एतत् सामान्यं सूत्रं वर्तते। तत्र अपवादसूत्रं वर्तते आतोनुपसर्गे कः
यदि आदंत शब्द धातु स्यात् तदा तु कर्तृर्थे तत्र क प्रत्ययो भवति। एतेन ज्ञायते आदन्तादतिरिक्तेभ्यः अन्येभ्यः सर्वेभ्यः धातुभ्यः कर्तृर्थे अण् प्रत्ययः उत्सर्गापवादन्यायेन ज्ञातुं शक्यन्ते। अतः व्याकरणम् आवश्यकम्। किंच असन्देहार्थं चाध्येयं व्याकरणं। तत्र शब्दः श्रूयते परञ्च व्याकरणस्य ज्ञानं नास्ति चेत्, स्वरस्य ज्ञानं नास्ति चेत् तदा तत्र समासः कः इति ज्ञातुं न शक्यते। यदि स्वरस्य ज्ञानम् अस्ति चेत् तदा स्वरेण समासस्य ज्ञानम्, असमासज्ञानेन तत्र अर्थस्य निर्णयः क्रियते इति। अतएव महाभाष्ये लिखितम् असन्देहार्थं चाध्येयं व्याकरणम्। स्थूलपृष्ठीमनड्वाहीम् आलभत। तत्र स्थूला चासौ पृष्ठी च स्थूलपृष्ठी, स्थूलानि प्रसन्ति यस्यासेयं स्थूलपृष्ठी। अत्र संदेहः जायते यत् स्थूला चासौ पृष्ठी इत्यपि स्थूलपृष्ठी भवति, स्थूलानि प्रसन्ति यस्यासेयं स्थूलपृष्ठी। तत्र गुरुणा उच्चारिते मंत्रे स्वरस्य सम्यक् ज्ञानेन निर्णयः कर्तुं शक्यते। यदि पूर्वपद प्रकृति स्वरस्य तदा बहुब्रीहि, यदि अन्तोदात्त स्वरस्य तदा तत्पुरुष इति। तो गुरुणा उच्चारिते स्वर श्रवणेन छात्रः निर्णयं करोति यत् अत्र बहुब्रीहि तत्पुरुषो वा समासः। अतः स्वरज्ञानार्थमपि संदेह विच्छेदार्थमपि व्याकरणस्य ज्ञानम् आवश्यकं वर्तते इति। तत्र पंच मुख्य प्रयोजनानि प्रोक्तानि। रक्षोः गमलग्गु संधियाः प्रयोजनमिति। तत्र विस्तरेण न वक्ष्यामि। तत्र आगमः यः अस्ति स प्रयोजकपरः वर्तते, अन्यानि च तत्र फलपराणि वर्तन्ते। अतएव प्रश्ने तत्र कानि पुनः अस्य प्रयोजनानि इत्युक्तम्, उत्तरे च प्रयोजनम् इत्युक्तम्। यतो हि प्रयोजनश्च प्रयोजनञ्च इति यदा द्वसमासः क्रियते तदा नपुंसकमनपुंसकेनैकवचनान्यतरस्याम् इति सूत्रेण तत्र विकल्पेन एकवद्भावो भवति। यदि किमपि पदं नपुंसकलिङ्गकं स्यात् अपरञ्च तद्भिन्नं लिङ्गकं स्यात् तदा तत्र यदि एकशेषः क्रियते चेत् द्वन्द्वसमासः क्रियते चेत् तदा तत्र भवति विकल्पेन एकवद्भावः। अतः यदा एकवद्भावः क्रियते तदा तु प्रयोजनम् इति, यदा एकवद्भावः न क्रियते तदा प्रयोजनानि इति। तत्र आगमः प्रयोजनपरः इति तत्र भाष्यादिग्रन्थेषु विवेचितो वर्तते। पुनश्च तत्र शब्दश्रवणेन संदेहः अर्थस्य ज्ञानं कुतः जायते तस्य विवेचनम् अस्ति। यथा तत्र एकः दृष्टान्तः अस्ति। उतत्वपश्यन्न ददर्शवाचम् उतत्वशृण्वन्न शृणोत्येनाम् उतत्वस्मै तन्वं विशस्त्रे जायेव पत्ये उषिति सुबासा। यथा कश्चित् एतादृशः जनः भवति यः पश्यन् अपि न पश्यति। कश्चित् एतादृशः जनः भवति यः शब्दं शृण्वन् अपि न शृणोति, अथवा वाणीं पश्यन् अपि स न पश्यति, वाणीं शृण्वन् अपि न शृणोति। परञ्च कश्चित् तादृशः जनः भवति तस्मै वाणी स्वकीयं स्वरूपं तथैव उद्घाटयति यथा काचित् सुबासा स्वस्मै पत्ये सर्वं प्रदर्शयति। तो व्याकरण ज्ञानवता पुरुषेण
शब्दस्य तादृशं स्वरूपं साक्षात् कर्तुं शक्यते यत् अत्र एषा प्रकृतिः अत्रायं प्रत्ययः अतः अस्य पदस्य अयं अर्थः इति। अतः वेदांगेषु व्याकरणस्य महत्त्वं सर्वातिशायी वर्तते इति। किंच अन्यदपि तत्र व्याकरणस्य महत्त्वं व्याख्यायता तत्र उक्तं यत् दुष्टः शब्दः यदि शब्दस्य उच्चारणे वैगुण्यं क्रियते तदा तस्य फलम् अपि द्विगुणं प्राप्यते। अवश्यमेव भोक्तव्यं कृतं कर्म शुभाशुभम् इति स्मृतिवचनम्। शुभम अशुभम वा यत्किमपि कर्म अस्माभिः अनुष्ठीयते तस्य फलं तु अस्माभिः नूनं प्राप्यते एव। यदा कश्चित् शब्दः अस्माभिः उच्चारणे दुष्यते तदा तस्य प्रभावो अपि दोषयुक्तः स्यात्। यदि तथैव उक्तम् अस्ति तत्र दृष्टान्तः अस्ति हेलयो हेलयः इति कुर्वन् परा बभूवुः। तत्र हे अरयः इति उच्चारणं कर्तव्यमासीत्। अरयः इत्यस्य स्थाने अलयः इति उच्चारणं कृतं। रेफस्य स्थाने लकारस्य उच्चारणं कृतं। तत्र वैगुण्यं जातं। वृत्रासुरस्य तत्र दृष्टान्तस्तु अस्माभिः दृश्यते एव। इन्द्र शत्रुर्वर्धस्व इति यत्त्वष्टुः पुत्रेण यज्ञः कृतः आसीत्। तत्र स्वरस्य वैगुण्यात् विपरीतं फलं जातं। तत्र इन्द्रः एव तस्य वृत्रस्य नाशयिता अभवत्। अतः वेदे स्वरतः वर्णतः मिथ्या प्रयुक्तः न तमर्थवाह। तत्रैव लिखितमस्ति स्वरतः वर्णतो वा मिथ्या प्रयुक्तो न तमर्थमाह स वाग्वज्रो यजमानं हिनस्ति यथेन्द्र शत्रुस्वरतो पराधात्। तो स्वरतः वर्णतः यदि मिथ्या प्रयुज्यते मंत्रः विशेषतः यागादौ तदा तस्य वैगुण्यं भवति। अतः यागादि कर्मणि स्वरदोषः न स्यात् वर्णदोषः न स्यात्। एतदर्थं व्याकरणस्य ज्ञानम् आवश्यकं वर्तते। येन पुरुषेण व्याकरणम् अधीतं स्यात् तेन इतरेषामपि अंगानाम् अध्ययनं कर्तुं शक्यते। यतोहि सर्वेष्वपि शास्त्रेषु शब्दाः एव प्रयुज्यन्ते। शब्दानां कः अर्थः कथम् अयम् अर्थः एतस्य ज्ञानं तु व्याकरणशास्त्रेण अपि भवति। किंच अन्यदपि दृष्टान्तं तत्र महाभाष्यादिग्रन्थेषु दृष्टम् अस्ति। यथा सक् तत्र भवति सक्तु भवति लोकभाषायां सत्तु इति उच्यते। यवानां चणकानां भर्जनं कृत्वा पिष्टन् तत्र पेषणेन यत् पिष्टान्नं जायते सक्तुरिति उच्यते। यथा तितौ न सक्तुः पुनन्तः भवन्ति तथैव व्याकरणज्ञानेन अपशब्देभ्यः साधुशब्दाः पृथक्कृत्य वैयाकरणैः प्रयुज्यन्ते। अतएव तत्रैव लिखितम् अस्ति यत् तत्र तितौ न पुनन्तः यथा सक्तून् पुनन्तः तस्य उपयोगः क्रियते तथैव व्याकरणशास्त्रेण अपशब्देभ्यः साधुशब्दान् विविच्य प्रयोगाः क्रियन्ते। तेन च पुण्यलाभो भवति इति।
पुण्यलाभस्तु अन्यत् फलं परञ्च लोके पदार्थबोधा इति तस्य तत्र प्रथमं तत्र फलम् अस्माभिः दृश्यते इति। महाभाष्येषु त्रयोदश गौणप्रयोजनानि तत्र व्याख्यातानि सन्ति। दुष्टः शब्दः यदधीतं यस्तु प्रयुङ्क्ते अविद्वांसः क्रमेण सर्वेषामपि उदाहरणानि वर्तन्ते। तत्र अविद्वांसः इत्यस्य विषयेपि चर्चा अस्ति यत् यदा अभिवादनं क्रियते तदा मन्वादिग्रन्थेषु अपि अभिवादनस्य क्रमः वर्तते। यदा कश्चित् शिष्यः स्वकीयं गुरुं उपेत्य अधीते चेत् तत्र सर्वप्रथमम् अभिवादनं क्रियते। यद्यपि तत्र गुरूणां पादस्पर्शनेन अभिवादनं विधीयते, व्यस्तपाणिना अभिवादेत् इति स्मृतिवचनम्, अथवा वाचा अपि अभिवादनं क्रियते। तत्र यदि अभिवादनं छात्रेण वाचा क्रियते सो नाम गोत्र उच्चारण पुरस्सरेण तदा प्रत्यभिवादन काले गुरुणा शिष्यस्य नाम्नि अन्ते प्लुतः प्रयोक्तव्यः। प्रत्यभिवादे अशूद्रे यश्च आचार्यः एवं न करोति तस्य कृते निंदा वर्तते। यथा कश्चित् देवदत्तः वदति अभिवादये देवदत्तोऽहं भोः, तदा गुरुः प्रत्यभिवादने वाक्यं प्रयुज्यते आयुष्मान् भव देवदत्त। अत्र देवदत्तस्य टेः प्लुतः आवश्यकः अस्ति। अतः व्याकरणज्ञानमन्त्रेण प्लुतस्य उच्चारणं कर्तुं न शक्यते, ज्ञातं वा न स्यात् तदा ते अविद्वांसः भवन्ति। अतः तथा अस्माभिर्न भाव्यम्, एतदर्थं व्याकरणस्य ज्ञानम् आवश्यकम् अस्ति। किञ्च शब्दाः शुकाः इव यदि वयं रटन्तः स्याम परञ्च तस्य अर्थज्ञानं न स्यात् तदा तथैव भवति यथा कश्चित् गर्थवः चन्दनं वहन् अपि असौ न जानाति यत् मम पृष्ठे चन्दनम् अस्ति। अतएव भाष्यकारः तत्रैव समाददत् अर्थज्ञान पुरस्सरम् अधीतम् यदधीतम् अविज्ञातं निगदेनैव शब्दते अनज्ञाविव शुष्केदो न तज्ज्वलति कर्हचित्। शुष्कम् अपि यदि इंधनं काष्ठं स्यात्, यदि अग्निना सह तस्य संयोगः न स्यात् तदा स न प्रज्वलति। यथा तथैव कंठीकृतं शास्त्रमपि अर्थज्ञानमन्त्रेण न प्रकाशतां याति। अतः अर्थज्ञानाय व्याकरणस्य अध्ययनम् आवश्यकम् अस्ति। एकम् अन्यत् अपि वेदमन्त्राणम् इदानीं वच्मि। यथा यज्ञादिकम् अनुष्ठीयते अस्माभिः तदा एकः मन्त्रः रक्षाबन्धनस्य मन्त्रः अस्ति। भवन्तः जानन्ति यदा वद्नन्दाक्षायणा हिरण्यघूषतानीकाय सुमनस्य माना तन्म आवद्नामि शतसारदायायुष्मान् जरदष्टिर्यथा सम्मैति। अयं हि मन्त्रः रक्षा मंत्रपदेन व्यपदिश्यते। यज्ञसमये यः आचार्यः भवति स यजमानाय रक्षाबन्धनं करोति अस्य मन्त्रस्य उच्चारण पुरस्सरेण। यदि लौकिकः मन्त्रः प्रयुज्यते चेत् तदा येन बद्धो बलिराजा दानवेन्द्रो महाबला तेन त्वां प्रतिबध्नामि रक्षे माचल माचल इति। अत्र उभौ वा पन्थानौ वर्तेते। यदि वैदिकाः स्युः, यदि वै वेदज्ञाः स्युः तदा वेदेन मन्त्रेण, यदि लौकिकाः स्युस्तदा पौराणिकेन मन्त्रेण अनुष्ठानं विधीयते इति द्विधा तत्र पन्थानौ कल्पितौ वर्तेते। तदा यद् रक्षामन्त्रः वर्तते तस्य अभिप्रायं भवन्तः अपि जानन्तु। ये वैदिकाः सन्तः अपि
मंत्रम कंठीकृताः सन्तः अपि अर्थम न जानन्ति तेषां कृते कियान् क्लेशः भवति यदि कश्चित् जयमानः कथयति आचार्य अस्य मन्त्रस्य कः अभिप्रायः कथम अयमेव मन्त्रः भवता प्रयुक्तः इति तदा अनर्थज्ञाः आचार्याः भवन्ति वदन्ति आवश्यकता नास्ति वेदमन्त्रम् उच्चारणीयम् अर्थज्ञानमपि उच्चारणीयं परञ्च अर्थस्य यदि अवबोधनं जनेभ्यः क्रियते चेत् तदा तेषां वेदाध्ययने प्रवृत्तिः स्यात् अतः सरलतया अर्थं बोधया यदा बध्नन् यत् रक्षासूत्रम् आबध्नन् हिरण्यं यद हिरण्यम आबध्नन् आबध्नन् शतानीकाय शतानीक नाम्ने राज्ञे कः कः आबध्नन् तो तत्रैव लिखिता यदा बध्नन् यदा बध्नन् हिरण्यं शतानीकाय सुवनस्य मा दाक्षायणा अर्थात दक्ष कुलोत्पन्नाः ये ब्राह्मणाः शुद्धान्तःकरणा यद हिरण्यं रक्षाबध्नं शतानीकाय आबध्नन् तन्म आबध्नामि तद रक्षासूत्रं तुभ्यम् अहम् आबध्नामि त्वाम् अहम् आबध्नामि कथं तस्य किं प्रयोजनं तत्रैव लिखितमस्ति शतशारदाय अर्थात शतम वर्षाय आयुष्याय जरदष्टिर जराम अश्नुते व्याप्नोति ति जरदष्टिर अर्थात प्राप्य वार्धक्य शरीरः श्याम अहमपि त अस्य रक्षा बंधनस्य एतत् प्रयोजनम् अस्ति यत् प्राचीनकाले दक्ष कुलोत्पन्नाः सुवनस्यमानाः शुद्धान्तःकरणाः ये ब्राह्मणाः आसन् ते राज्ञा जनकस्य कुले शतानीको नाम कश्चित् प्रसिद्धः राजा तस्मै हिरण्यं हिरण्यमयं रक्षासूत्रम् आबध्न तन्म आबध्नामि अहं त्वाम् आबध्नामि अथवा अहं बध्नामि प्राप्य वार्धक्य शरीर संजीवे एवं च शतं वर्षाणि जीवेम इति अभिलाषया आबध्नामि अतः व्याकरण ज्ञानेन वेद मंत्राणाम अर्थ ज्ञानम स्यात् वेद मंत्राणाम अर्थ ज्ञाने कर्मणि प्रवृत्ति स्यात् अतः वेदांगेषु व्याकरणं प्राधान्यं वर्तते कमपि अन्य मंत्रमपि यदि उपस्थापयामि अस्माकं तत्र शुभकर्मणि तुर्वाक्षत मंत्रः दीयते ब्रह्मन् ब्रह्मणो ब्रह्मवर्चसी जायतामाराष्ट्रे राजन्यः शूरैकव्योति भारतो जायतां दुग्धिर्धेनुर्बोढा डड्वाना सुसप्ति पुरंदर्जोखा जिष्णो रथेस्ता सवेयो युवाश्च यजमानस्य वीरो जायतां निकामे निकामिनः पर्यन्यो वर्षतु फलवत्योर ओषधयः पच्यन्तां योगक्षेमो न कल्पताम् इति अस्य मंत्रस्य यदि अर्थः ज्ञायेत तदा सर्वेषां कृते कियान् लाभः स्यात् अत्र ब्रह्मणादारभ्य यावन्तः प्राणिनः सन्ति तेषां सर्वेषां कृते मङ्गलकामना अस्ति ब्राह्मणः ब्रह्मवर्चसी आजायताम् यः ब्राह्मणः सः ब्रह्मवर्चस्कामः भवेत् इति कामना राजन्यशूरः जहाँ राजन्यः क्षत्रियः राजन्य तत्र क्षत्रिय विशेष राज्ञो यत् जाता भेवेति राजन शब्दात् यत् प्रत्यय भवति जातौ अर्थे अतः क्षत्रिय जाति राजन्यशूरः ईशव्यः अर्थात वारक्षेपण कुशलः
अतिव्याधि आखेट कर्मणि निष्णातः। तो राजन्यः ईशव्यः स्यात्, शूरः स्यात्, अतिव्याधि स्यात् इति तत्र कामना। दोग्धिर् पुरंधिर यह नगर स्त्री सा तत्र पुरंधिर जोषा, जोषा स्त्री पुरंधरी स्यात्। जिष्णु रथेष्ठा राज्ञः विशेषत यापि अस्ति। राजा जिष्णु स्यात्, जेतुम् इच्छु स्यात्। त एवं क्रमेण तत्र गो दोग्ध्री स्यात्, दुग्ध प्रदात्री भवेत्। राज्ञः यः पुत्रः सभ्यः भवेत्। सभेयो युवा अस्य यजमानस्य, अस्य यजमानस्य यः पुत्रः स सभेयः स्यात्, सभ्यः स्यात्। एवं क्रमेण यदि मंत्राणाम् अर्थस्य ज्ञान पुरस्सरं विवेचनं क्रियते, यज्ञानुष्ठानम् अनुष्ठीयते चेत् तदा महान् लाभः भवति। अतः अस्माकम् अध्यापकानाम् एतत् दायित्वं वर्तते यत् छात्राणां कृते सर्वप्रथमं सामान्यतया व्याकरणस्य ज्ञानं भवेदेव। सामान्य व्याकरणस्य ज्ञानात् अनन्तरम् अर्थज्ञाने तस्य प्रवृत्तिर्भवति एवं च जिज्ञासा जायते इति। अतः इदानीं ये अस्माकं प्रकाशरञ्जन महोदयाः, अन्ये ये वेद विभागीयाः आचार्याः सन्ति, तैः एतादृशः प्रकल्पः अनुष्ठीयते, महती लाभाय भवति। अनेन व्याजेन अनेके ये वक्तारः भवन्ति ते स्वकीयं विषयं सज्जीकृत्य उपस्थापयन्ति। श्रोतारः ये भवन्ति न केवलम् अस्माकं परिसरेषु अपितु समग्रेपि देशे ये श्रोतारः भवन्ति ते शृण्वन्ति, लाभान्विताः भवन्ति। अतः अन्ते च प्रकाशरञ्जन रञ्जन महोदयाय वर्धापनं शुभाशीः तत्र अस्माभिः प्रदीयते। यत् ते युवानः सन्तोपि जागरूकाः सन्ति, वेदस्य प्रचारः प्रसारः भवेत्, विभागस्य अभिवृद्धिर्भवेत्, सचिन्तिकाः सन्ति। अतः एते पुनः अस्माभिः वर्धाप्यन्ते इत्युक्त्वा एनं कार्यक्रमम् अत्रैव परिसमापयामि। ये अन्ये श्रोतारः सन्ति तेभ्यः स्वकीयं हार्दं धन्यवादं वितीर्य स्वकीयम् अत्रैव परिसमापयामि। पुनः कदाचित् अवसरः स्यात् तदा अन्यं विषयं गृहीत्वा अहम् उपस्थितः स्याम्। सर्वेभ्यः एकतन्त्रेण धन्यवादं वितनोमि। धन्यवादः। Finish.